प्रक्षाल्य ओं केशवाय स्वाहा ओं नारायणाय स्वाहा ओं माधवाय स्वाहा ओं गोविंदाय नमः पुनराजन्यास्तं प्रक्षाल्य ओं केशवाय स्वाहा ओं नारायणाय स्वाहा ओं माधवाय स्वाहा ओं गोविंदाय नमः गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः प्राणानाम्या ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्यम् ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओं आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः स्वरो చేతి శుభ్రం చేసుకో అక్షతలు పుష్పాలు यजमानस्य उपात्त दुर्तक्षेद्वारा श्री परमेश्वर प्रीत्यर्थं शिवशंभूराज्ञया प्रवर्तमानस्य आद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहगन्धे वैवस्वतं नन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भारतखण्डे मेरोर्दक्षिणभागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावर्योर्मध्यप्रदेशे श्रीविजयराजराजेश्वरी देवता सन्निधौ श्री विजयलक्ष्मी देवता सन्निधौ अस्मिन् वर्तमान व्यावहारिकचान्द्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये स्वस्ति श्रीशोभकृष्णां संवत्सरे उत्तरायणे श्रीनिवासराव नामधेयस्य धर्मपत्नी कल्याणी नाम्न्याः देवी दीक्षिता चंदना नाम्न्याः संतोष बालाजी नामधेयस्य श्री बालाजी फूड्स व्यापाराभिधिनधिनाभिवृद्ध्यर्थं श्री बालाजी स्वीट्स व्यापाराभिधिनधिनाभिवृद्ध्यर्थं सानिकुलगोत्रोद्भवस्य मुरली मोहन नामधेयस्य विजयलक्ष्मी नाम्न्याः हरिप्रसाद पृथ्वी नाम्न्याः लिटिल वरन व्यापाराभिधिनधिनाभिवृद्ध्यर्थं श्रीमान श्रुतगोत्रोद्भवस्य निडुमालगोत्रोद्भवस्य सांबशिवराव नामधेयस्य सुकन्या नाम्न्याः काव्या नाम्न्याः गौतम नामधेयस्य कुटुम्बसमेतस्य चिरकुणोलगोत्रोद्भवस्य श्रीनिवास नामधेयस्य रजिता नाम्न्याः उपेन्द्रचन्द्रचौधरी नामधेयस्य जयचन्द्रचौधरी नाम्न्याः कुटुम्बसमेतस्य धनञ्जय गोत्रोद्भवस्य गंगराजो नामधेयस्य लैलावती नाम्न्याः कुटुम्बसमेतस्य चंदकुलगोत्रोद्भवस्य उपेन्द्रराव नामधेयस्य लक्ष्मीपार्वती नाम्न्याः कुटुम्बसमेतस्य बुधुनकुलगोत्रोद्भवस्य वीरवेङ्कटसत्यनारायण नामधेयस्य सत्यकुमारी नाम्न्याः कुटुम्बसमेतस्य मूलकुलगोत्रोद्भवस्य वेङ्कटहनुमन्तराव नामधेयस्य कुटुम्बसमेतस्य मारेल्लगोत्रोद्भवस्य श्रीनिवास शेड्डी नामधेयस्य श्रीवाणी नाम्न्याः कुटुम्बसमेतस्य मध्यकुलगोत्रोद्भवस्य जगदीश बाबू नामधेयस्य वसुंधरा देवी नाम्न्याः कुटुम्बसमेतस्य मिथुनकुलगोत्रोद्भवस्य वेङ्कटेश्वरराव नामधेयस्य देविका राणी नाम्न्याः कुटुम्बसमेतस्य ग्रन्थिशीलगोत्रोद्भवस्य गणेश कुमार नामधेयस्य जयभारती नाम्न्याः कुटुम्बसमेतस्य पमिडिपल्लगोत्रोद्भवस्य रमेश बाबू नामधेयस्य वेङ्कटरमणा नाम्न्याः कुटुम्बसमेतस्य अनङ्कुलगोत्रोद्भवस्य दुर्गाचन्द्रशेखर नामधेयस्य अलवेलमङ्गम्मा नाम्न्याः कुटुम्बसमेतस्य दासनोल्लगोत्रोद्भवस्य रामशेषय्य नामधेयस्य वेङ्कटरत्नं नाम्न्याः राणी नाम्न्याः रमेश ज्योति नाम्न्याः कुटुम्बसमेतस्य देशट्लगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य दुर्गा भवानी नाम्न्याः कुटुम्बसमेतस्य धनञ्जय गोत्रोद्भवस्य किरण नामधेयस्य विन्ध्यापूर्णिमा नाम्न्याः कुटुम्बसमेतस्य पैडिबालगोत्रोद्भवस्य मोहन नागमल्लेश्वरराव नाम्न्याः शिरीषा नाम्न्याः कुटुम्बसमेतस्य पेबालगोत्रोद्भवस्य किरण बाबू नामधेयस्य भवानी नाम्न्याः कुटुम्बसमेतस्य कामचिट्लगोत्रोद्भवस्य कुशनाथगुप्ता नामधेयस्य शैलजा नाम्न्याः कुटुम्बसमेतस्य पमिडिपल्लगोत्रोद्भवस्य श्रीधर नामधेयस्य लक्ष्मी तुलसी नाम्न्याः कुटुम्बसमेतस्य धनञ्जय गोत्रोद्भवस्य रामराजु नामधेयस्य रति देवी नाम्न्याः कुटुम्बसमेतस्य अनङ्कुलगोत्रोद्भवस्य साईकृष्ण नामधेयस्य लक्ष्मी नाम्न्याः कुटुम्बसमेतस्य अनङ्कुलगोत्रोद्भवस्य वेङ्कटरत्नं नाम्न्याः कुटुम्बसमेतस्य धनञ्जय गोत्रोद्भवस्य रामराजु नाम्न्याः रति देवी नाम्न्याः कुटुम्बसमेतस्य धनञ्जय गोत्रोद्भवस्य आदित्य नामधेयस्य संजना नाम्न्याः कुटुम्बसमेतस्य चन्दकुलगोत्रोद्भवस्य वेङ्कटेश्वरलु नामधेयस्य प्रेम कृष्ण नामधेयस्य लक्ष्मी अलेख्या नाम्न्याः कुटुम्बसमेतस्य नागलगोत्रोद्भवस्य रामबाबू नामधेयस्य
ललितानाम्न्याः देवश्रीनाम्न्या च कुटुम्बसमेतस्य ग्रन्थिशिलगोत्रोद्भवस्य चिरञ्जीविनामधेयस्य सावित्रम्मानाम्न्या च कुटुम्बसमेतस्य पस्पुनोलगोत्रोद्भवस्य सायसन्दीपनामधेयस्य रोहिणीनाम्न्या च कुटुम्बसमेतस्य पमिडिपल्लगोत्रोद्भवस्य मोहन्नागमल्लेश्वररावनामधेयस्य शिरीषानाम्न्याः भव्यश्रीनाम्न्याः मोहितनामधेयस्य कुटुम्बसमेतस्य वीरवाकुलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य अरुणभानुनाम्न्या च कुटुम्बसमेतस्य पमिडिपल्लगोत्रोद्भवस्य रमेश बाबुनामधेयस्य वेङ्कटरमणानाम्न्या च कुटुम्बसमेतस्य पोगुनोलगोत्रोद्भवस्य षण्मुखानामधेयस्य कुटुम्बसमेतस्य पेपालगोत्रोद्भवस्य किरण् बाबुनामधेयस्य भवानीनाम्न्या च कुटुम्बसमेतस्य नागुलगोत्रोद्भवस्य कोटेश्वरवरप्रसादनामधेयस्य नागसत्यवानीनाम्न्या च कुटुम्बसमेतस्य कोडिगोत्रोद्भवस्य गौरीनाम्न्याः अभिषेकनामधेयस्य अभिनन्नाम्न्या च कुटुम्बसमेतस्य इनकालगोत्रोद्भवस्य श्याम अनिरुद्धनामधेयस्य कुटुम्बसमेतस्य पिप्पलगोत्रोद्भवस्य राजशेखरनामधेयस्य प्रियाङ्कानाम्न्या च कुटुम्बसमेतस्य चन्दनोलगोत्रोद्भवस्य नागेश्वररावनामधेयस्य ललितालक्ष्मीनाम्न्या च कुटुम्बसमेतस्य चन्दनोलगोत्रोद्भवस्य वेङ्कटपुन्नारावनामधेयस्य सत्यवानीनाम्न्या च कुटुम्बसमेतस्य पच्चन्दलगोत्रोद्भवस्य वेङ्कटाप्पारावनामधेयस्य निर्मलानाम्न्याः जयश्रीनाम्न्याः हेमनागधृतीनाम्न्या च कुटुम्बसमेतस्य चन्दनालगोत्रोद्भवस्य सुभाषचन्द्रबोसनामधेयस्य नागलीला उक्थैर्यज्ञेषु वर्धते आपो वा इदं सर्वं विश्वभूतान्यापप्राणा वा आपशव आपोन्नमापो मृतमापः सम्राडापो विराडापः स्वराडापश्चन्दागुस्यापो ज्योतिगुष्यापो यजोगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः स्वराप ओम पुष्पाणि तिप्पण्डि गंगे च यमुने कृष्णे गोदावरी सरस्वती नर्मदे तुंदुकावेरी जौजलेऽस्मिन् सन्निधिं कुरु अथ कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष पूजा सामग्रीपై నీచలను देवं सम्प्रोक्ष गणपतिపైన आत्मानं सम्प्रोक्ष మీ పైన చల్లుకోండి अपवित्र पवित्रो वा सर्वावस्थांगतोऽपि वा स्मरेत् पुण्डरीकाक्षं सभाख्याभ्यन्तरशुचिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः अक्षतలు తీసుకోండి आदौ निर्विघ्नेन प्रथमाप्यर्थं श्रीमन्महागणाधिपति पूजां कर्ष्ये पुष्पालु गणानान्त्वा गणपतिं हवामहे कविं कवीनां पमश्रवस्तं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोदिभिस्येदतातनं पादयोः पाद्यं पाद्यं समर्पयामि हस्तेषु अर्घ्यमर्घ्यं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि स्नपयामि स्नानम् आरभेत् चलतु उंडन् आपोहिष्ठामयो भुवस्तान ऊर्जे दधातनः महेरणाय जक्षते यो शिवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जिन्मथ आपो जनयताचनः ओं श्रीमहागणाधिपतिदेवताभ्यो नमः शुद्धोदकस्नानं समर्पयामि स्नानान्तरं शुद्धाचमनीयं समर्पयामि अक्षतलु पुष्पाలు తీసుకోండి ओं अभिवस्त्रा सुवचनान्यर्षाभिधेनो सुदुगा पूजमानः अभिचन्द्रावृत्तवेनो हिरण्याभ्यश्वान् रथिनो देवतोमा ओं श्री विजयगणपतिदेवताभ्यो नमः वस्त्रयुग्मं समर्पयामि అక్కడ పెట్టి నమస్కారం చేసుకోండి పుష్పాలు తీసుకుందాం यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यस्साजं पुरस्तात् आयुष्यमग्रं प्रतिमञ्जशुभ्रं यज्ञोपवीतं बलमस्तु तेजः श्रीमहागणाधिपतिदेवताभ्यो नमः यज्ञोपवीतार्थे पुष्पाणि समर्पयामि ఒక పుష్పం తీసుకొని గంధంలో ముంచి అక్కడ పెట్టేసేయండి గంధద్వారా అందురాదర్శాం నిత్యపుష్టాంకరీషిణీం ఈశ్వరీకం సర్వభూతానాం తామిహోపక్వయే శ్రియం కుంకుమలో श्रीमहागणाधिपतिदेवताभ्यो नमः गंधं समर्पयामि गंधस्योपरलङ्करणार्थं कुङ्कुमं समर्पयामि अक्षतలు తీసుకోండి కుంకుమ పెట్టారు आयने परायणे दूर्वा आरोहन्त पुष्पिणीः हृदाश्च पुण्डरीकानि समुद्रस्य ग्रहा इमे श्रीमहागणाधिपतिदेवताभ्यो नमः अक्षतानि समर्पयामि पुष्पैः पूजयामि पुष्पाలు తీసుకొని మహాగణపతయే నమః అనుకుంటూ పెడుతుంది ओं महागणपतये नमः ओं सुमुखाय नमः ओं एकदन्ताय नमः ओं कपालये नमः ओं गजाननाय नमः ओं गणाध्यक्षाय नमः विघ्नराजाय नमः ओं दौमतुराय नमः ओं सुराध्यक्षाय नमः ओं पञ्चहस्ताय नमः ओं पार्वतीनन्दनाय नमः ओं शिवप्रियाय नमः ओं शीघ्रकारिणे नमः ओं कैलासवासिने नमः ओं कवचिने नमः ओं कठोराय नमः ओं वनस्पत्युर्भवेत् दिव्यैनानागन्धैस्संयुतः आग्रयस्सर्वदेवानां धूपोऽयं प्रतिष्ठितां श्रीमहागणाधिपतिदेवताभ्यो नमः धूपमाग्रापयामि दीपानि చూపించండి
సాక్షాత్ ప్రత్యక్షదీపం దర్శయామి ధూపదీపానంతరం శుద్ధాచమనీయం సమర్పయామి నైవేద్యం. అరటిపళ్ళు ఒక 2 సంత్రాలు అరటిపళ్ళు ప్రోక్షణ చేయండి వాటిపైన. ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. సత్యం త్వత్తేన పరిచించామి అమృతమస్తమృతోపస్తరణమసి చూపించండి 5 సార్లు. ఓం ప్రాణాయ స్వః, ఓం అపానాయ స్వః, ఓం జ్ఞానాయ స్వః, ఓం దానాయ స్వః, ఓం సమానాయ స్వః, ఓం పరబ్రహ్మణే స్వః. మధ్యే మధ్యే పానీయం సమర్పయామి. మళ్ళీ ప్రోక్షణ చేయండి పాదాల దగ్గర. అస్తో ప్రక్షాళయామి పాదౌ ప్రక్షాళయామి. ఓం భోగీఫలైస్సకర్పూరైర్నాగవల్లీదలైరితం ముక్తాచూర్ణసమాయుక్తం తాంబూలం ప్రతిగృహ్యతాం. శ్రీ మహాగణాధిపతి దేవతాభ్యో నమః. తాంబూలం సమర్పయామి. ఓం హిరణ్యపాత్రం మధు పూర్ణం దదాతి మతజ్యోతానేతి ఏకదా బ్రహ్మణోపహరతి ఏకదైవ యజమానాధిపత్యమయం. ఓం శ్రీ మహాగణాధిపతి దేవతాభ్యో నమః. ఆనందకర్పూర దివ్యమంగళ నీరాజనం దర్శయామి. నీరాజనాంతే శుద్ధాచమనీయం సమర్పయామి. నమస్కరోమి రక్షాని ధారయామి. జై బోలో గణేష్ మహారాజ్ కీ జై. మాహం పుణ్యాత్మా పుణ్యసంభవః త్రాహి మాం కృపయా దేవా శరణాగతవత్సల. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ. తస్మాత్ కారుణ్యభావేన రక్ష రక్ష గణాధిప. శ్రీ మహాగణాధిపతి దేవతాభ్యో నమః. ఆత్మప్రదక్షిణ నమస్కారాన్ సమర్పయామి. వేసేసి నమస్కారం చేసుకో. మళ్ళీ అక్షరాలు తీసుకుని కొద్దిగా చెప్పండి. మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాధిప యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తు మే. అనయా ధ్యానావానాదిషోడశోపచార పూజ్యా చ భగవతా సుప్రీతా ప్రసన్నా వరదా భవతు. ఏతత్ఫలం శ్రీ విఘ్నేశ్వరార్పణమస్తు. చేతిలో కొన్ని నీళ్ళు తీసుకొని నీళ్ళు కింద వదిలిపెట్టేసి అక్షతలు అక్కడ వేసి నమస్కారం చేసుకోండి. మీరు పోయండి. అక్షతలు అక్కడ వేసేసి చేతిలో నీళ్ళు పోయండి. అక్షతలు అక్కడ వేసి నమస్కారం చేసుకోండి. హనాకం మహిమానస్సందే యత్ర పూర్వేదాధ్యాః సంధి దేవాః. శ్రీ మహాగణాధిపతయే నమః. యథాస్థానం ప్రవేశయామి శోభనార్థే పునరాగమనాయ చ.